आदरणीय शिबिराधिकारी महोदय, उपस्थिताः सर्वे सहपतिकाः, अद्य एतस्मिन् ब्राह्मी मुहूर्ते वयं सर्वे अपि भारतमातुः पादकमलयोः पुष्पार्चनं कृतवन्तः। किञ्च भारतमातुः पादकमलयोः दीपं प्रज्वालितवन्तः, एवं मातृ अर्चनां कृतवन्तः, भारतमातुः पूजां कृतवन्तः। अयं कश्चन भक्तिपूर्णः, श्रद्धापूर्णः, सांकेतिकः, भावपूर्णः कार्यक्रमः। दीपः अंधकारं निवारयति। अद्य भारते यः अंधकारः अस्ति, सः अंधकारः अस्माभिः निवारणीयः। संस्कृतस्य पुनरुत्थानाय, संस्कृत्याः पुनरुत्थानाय, भारतस्य वैभवाय च अस्माभिः अस्माकं जीवने यत् कार्यं करणीयं, तस्य कार्यस्य संकल्परूपेण अद्य एतस्य दीपस्य प्रज्वालनं कृतवन्तः। अस्मिन् पावने काले अस्माभिः सर्वैः किञ्चित् चिन्तनं करणीयम्। किं चिन्तनम्? भारतस्य एतस्मिन् कष्टकाले, संस्कृतस्य एतस्मिन् कष्टकाले मम पात्रं किम्, मम कार्यं किम्, मम जीवनं कीदृशं भवेत्, मम जन्मनः उद्देशः कः, मम जन्मनः सार्थकता केन प्रकारेण, मया एतस्मिन् जीवने किं करणीयं, किं मम जीवने प्राप्तिः उपभोगः भोगः एव प्रधानः, उत त्यागः परिश्रमः जिज्ञासा चिकीर्षा एतेषां प्राधान्यमस्ति, केन कार्येण मम जन्म सार्थकं भवेत्, एतस्मिन् जन्मनि मया प्रधानतया किं करणीयं, किं साधनीयम्, एतान् प्रश्नान् वयं कुर्यामः। ये जीवने किञ्चित् साधयितुम् इच्छन्ति ते स्वल्पचिन्तनं न कुर्वन्ति, अल्पचिन्तनं न कुर्वन्ति, महत् चिन्तनं कुर्वन्ति, उन्नतचिन्तनं कुर्वन्ति, पवित्रचिन्तनं कुर्वन्ति, उदात्तचिन्तनं कुर्वन्ति। ये सफलजीवनं कर्तुम् इच्छन्ति ते क्षुद्रस्वार्थचिन्तनं न कुर्वन्ति, अपि तु विशालचिन्तनं कुर्वन्ति। केवलं स्वस्य एकस्य सुखं न, मम कुटुम्बस्य सुखं केवलं न, विशालस्य समाजकुटुम्बस्य सुखं हितं चिन्तयेम। एवं जीवने यदि किञ्चन महत् कार्यं करणीयं, पवित्रकार्यं करणीयं, तर्हि संस्कृतभाषामाध्यमेन समाजे ये अस्माकं कष्टपीडिताः बान्धवाः सन्ति, तेषां दुःखनिवारणस्य, तेषाम् अज्ञाननिवारणस्य एतत् श्रेष्ठकार्यम् अस्माकं जीवनस्य प्रधानं कार्यं भवितुमर्हति।
एतस्मिन् कालखण्डे अस्माकं जन्म अभवत् इति दुःखमपि सन्तोषः। दुःखमेतदर्थं यत् संस्कृतस्य अपि च भारतस्य ज्ञानपरम्परायाः वर्तमानदयनीयस्थितिः एताभ्यां नेत्राभ्यां द्रष्टव्यम् आपतितम् इति दुःखम्। यथा वयं जानीमः प्राचीनकाले वेदानां एकसहस्र एकशत द्वात्रिंशत् शाखाः आसन्, परन्तु अद्य केवलं त्रयोदशशाखाः उपलभ्यन्ते। सहस्रम् उपनिषदः इति प्राचीनं वाक्यम्, एकसहस्रम् उपनिषदः आसन्, परन्तु अद्य उपशतम् उपनिषदः उपलभ्यन्ते, अन्य नवशतम् उपनिषदः न सन्ति, न लभ्यन्ते। बह्वीनां शास्त्राणाम् अद्य ज्ञातारः विद्वांसः तु न सन्ति, ग्रन्थाः अपि केषाञ्चन न लभ्यन्ते। अत्र मैसूरुमध्ये महाराजसंस्कृतमहाविद्यालयः अस्ति, यस्मिन् सांख्य इत्यादि बहुषु विद्वत्कक्ष्यासु पञ्चविंशति त्रिंशत् अधिकवर्षेभ्यः न छात्राः न अध्यापकाः, ते विभागाः एव पिहिताः। चतुःशास्त्रपण्डितः इति गुरुः पूर्वं बहूनाम् आसीत्, अद्य तादृशचतुःशास्त्रपण्डितः इति कथनयोग्यः एकः एव अस्ति, तस्यापि वयः नवत्यधिकम्। एवं ज्ञानस्तरस्य ह्रासः जायमानः अस्ति। सद्यः एव विद्वान् रङ्गनाथशर्मा इति कर्णाटकस्य महान् विद्वान् अस्ति, तदनन्तरं तादृशः कः प्रश्नः उदेति। एवम् एतादृशी स्थितिः अग्रिमदशसु वर्षेषु इतोपि कठिनतरा भवितुमर्हति। शिक्षाक्षेत्रमात्रम् अद्य संस्कृतस्य एकमात्रं स्थानम् अवशिष्टमस्ति, तस्मात् शिक्षाक्षेत्रात् अपि संस्कृतम् अपगच्छेत्। अपगतं चेत् आश्चर्यं नास्ति। तर्हि एतादृशकठिनस्थितिः अस्माभिः अस्माकं जीवने द्रष्टव्यम् आपतितम् इति अस्माकं दुःखविषयः, परन्तु सौभाग्यविषयः अपि अस्ति, आनन्दविषयः अपि अस्ति। कः सः? मातुः कष्टकाले सेवां कर्तुं वयम् अवसरं प्राप्नुवन्तः स्मः। दशवर्षाणाम् अनन्तरं, विंशतिवर्षाणाम् अनन्तरं, त्रिंशत् वर्षानन्तरं, पञ्चाशत् वर्षानन्तरं ये जायेरन् तेषाम् एतादृशं भाग्यं न स्यात्। अस्माभिः अद्य अवसरः लभ्यमानः अस्ति। कः अवसरः? जनानां सर्वेषां संस्कृतशिक्षणस्य अवसरः, जनानां हृदयेषु स्वाभिमानजागरणस्य अवसरः। संस्कृतशिक्षणक्षेत्रे नवनवप्रयोगाणाम् अवसरः, प्राचीनग्रन्थेषु विद्यमान अद्य उपयोगिनां विषयाणाम् आविष्कारस्य अवसरः, प्राचीनसत्यस्य नूतनतया व्याख्यानस्य अवसरः, सम्भाषणतः शास्त्रपर्यन्तं कार्यकरणस्य अवसरः। हलो संस्कृतिं परिमार्ज्य हरि ओं संस्कृतेः आनयनस्य अवसरः। एतादृशे
विशिष्टे कार्ये अस्माकं जीवने सहयोगस्य सहभागस्य सहकार्यस्य सक्रियतायाः अवसरः। अतः एतस्मिन् समये वयं मनसि एकाग्रतया चिन्तयित्वा यदि अद्य वयं जीवने कश्चन कञ्चन संकल्पं कुर्मः तर्हि अस्माकं जीवने नूतन अध्यायस्य प्रारम्भः भवितुम् अर्हति। अद्य पर्यन्तं मम जीवनं यादृशमपि स्यात्, परन्तु इतः परं मम जीवने नूतन अध्यायस्य प्रारम्भः भवेत् इति यदि वयम् इच्छेम तर्हि अस्माकं जीवने नूतन अध्यायस्य प्रारम्भः भवितुम् अर्हति। सः नूतन अध्यायः संस्कृतस्य नवोत्थान इतिहासस्य नूतन अध्यायः भवितुम् अर्हति। सः नूतन अध्यायः भारतस्य पुनरुत्थानस्य नूतन अध्यायः भवितुम् अर्हति। सः नूतन अध्यायः धर्मसंस्थापनकार्यस्य नूतन अध्यायः भवितुम् अर्हति। सः नूतन अध्यायः सामाजिकसामरस्यस्य नूतन अध्यायः भवितुम् अर्हति। राष्ट्रियभावैक्यस्य नूतन अध्यायः भवितुम् अर्हति। तस्य नूतन अध्यायस्य प्रारम्भः अद्य अत्र दीपज्वालनेन आरब्धः भवितुम् अर्हति। यदि मम जीवने, समाजजीवने, भारतस्य राष्ट्रजीवने अहं नूतन अध्यायस्य प्रारम्भं करोमि इति यदि अहं मम जीवने यदि किञ्चन ध्येयं स्वीकरोमि, सः ध्येयदीपः अद्य ज्वालितः इति चिन्तयतु भवता। अत्र भवता भवत्या यः दीपः ज्वालितः सः दीपः दीपज्वालनं स्वस्य हृदये ध्येयदीपज्वालनं यदि स्यात् तर्हि तस्य दीपज्वालनस्य अर्थपूर्णता भवति। न केवलं मम हृदये तादृशस्य ध्येयदीपस्य ज्वालनं, अस्माकं प्रदेशं गत्वा सर्वेषां हृदयेषु एतादृशध्येयदीपः ज्वालनीयः। अस्माकं दीपेन केवलं दीपं ज्वालयितुं शक्यते नान्येन, तथैव यदि अस्माकं हृदयेषु ध्येयदीपः अस्ति तर्हि एव इतरेषां जीवने वयं ध्येयम् आनेतुं शक्नुयाम। जीवनस्य सुदिशि गमनाय ध्येयं निश्चेतव्यम्। अतः अपि अस्माभिः अस्माकं हृदयेषु ध्येयदीपः ज्वालयति। अपि च अद्य दीपज्वालनपूर्वकं यः सङ्कल्पः कृतः, यः एषः सङ्कल्पदीपः अस्माभिः अस्माकं मनस्सु ज्वालितः स्थापितः, न तु मोबैल् मध्ये फोटो स्वीकृत्य तत् फोटो वयम् अस्माकं हृदये अस्माकं मोबैल् उपकरणे फोटो तत् स्थापयामः, तच्चित्रं तं दीपं वयम् अस्माकं स्मृतिपटले स्थापयामः, अस्माकं हृदये भावपूर्णस्थाने स्थापयामः, चिरं स्थापयामः, प्रज्वालितं स्थापयामः। सः ध्येयदीपः न केवलं ज्वलति, प्रज्वलति, उज्ज्वलति, निरन्तरं ज्वलति, अखण्डं ज्वलति, जीवनस्य अन्तिमश्वासपर्यन्तं सः ध्येयदीपः प्रखरतया प्रज्वाल्यमानः स्यात्। निर्जीव फोटो मध्ये दीपः न ज्वलति, सजीवहृदये सः ध्येयदीपः ज्वलति। एषः दीपः बहुधा अस्मान् उपकरोति। कार्यक्षेत्रे यदा कार्याणि कुर्मः नानाविधानि कष्टानि आयाति। कण्टकाकीर्णमार्गः, कष्टानि मा सन्तु इति वयं न चिन्तयामः, कष्टानि सन्तु, परन्तु तानि कष्टानि तर्तुं
भगवान अस्मभ्यं विवेकं ददातु, बुद्धिं ददातु, शक्तिं ददातु, बलं ददातु इति प्रार्थयामि। भगवान बुद्धः उक्तवान् आत्मदीपो भव। बुद्धः शिष्येभ्यः कार्यकर्तृभ्यः उक्तवान् आत्मदीपो भव। अन्यत्र दीपः न भवति, अन्तरङ्गे यः दीपः भवति तेन प्रकाशेन भवान् गन्तुं शक्नोति। सर्वैः अपि कार्यकर्तृभिः आत्मदीपैः भवितव्यम्। तस्य आत्मदीपत्वस्य अत्र वयं मातुः सम्मुखे दीपज्वालनेन वयम् आत्मदीपत्वगुणम् आत्मसाक्षात्कर्तुं प्रयतितवन्तः। किञ्च अन्धकारमये मार्गे यदा गम्यते लघु अपि दीपः अहं लघुदीपः सर्वत्र प्रकाशं प्रसारयितुं न शक्नोमि इति न चिन्तये। अन्धकारमये प्रदेशे लघु अपि दीपः किलोमीटर दूरे विद्यमानाय जनाय दिशं दर्शयति, मार्गं दर्शयति। सहस्रशः जनानां कृते एकः दीपः दिशां दर्शयितुं शक्नोति, मार्गं दर्शयितुं शक्नोति। अतः अत्र विद्यमानस्य एकैकस्य कार्यकर्तुः हृदये सः ध्येयदीपः अस्ति। सः ध्येयदीपः एकोऽपि दीपः सहस्रशः जनानां कृते मार्गं दर्शयितुं शक्नोति। एवमेव एतदपि वयं चिन्तयामः, यथा रवीन्द्रनाथ ठाकुरः उक्तवान् आसीत्, सर्वत्र अन्धकारः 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 इति कथनेन प्रयोजनं नास्ति, मौनम् एकं दीपं ज्वालयतु, सर्वत्र प्रकाशः भवति। एवमेव अद्य विद्यमानानां सामाजिकसमस्यानां, राष्ट्रीयसमस्यानां, संस्कृतसम्बद्धसमस्यानां विषये रोदनेन प्रयोजनं नास्ति, अस्माभिः मौनं संस्कृतपाठः करणीयः। स्थाने स्थाने ग्रामे ग्रामे सम्भाषणशिबिराणि चालनीयानि, निरन्तरं चालनीयानि। नन्दादीपः इति कथ्यते शब्दः अस्माभिः ज्ञायते, अखण्डज्योतिः इति शब्दः अस्माभिः ज्ञायते। अद्य यं दीपं वयम् अस्माकं हृदयेषु ज्वालितवन्तः एषः दीपः अपि नन्दादीपः भवेत्, अखण्डज्योतिः भवेत्। दीपस्य एतस्य द्वारा वयं मातुः आराधनां कृतवन्तः, अस्माकं जीवनम् अपि मातुः आराधना भवेत्। एतस्मिन् संस्कृतपुनरुज्जीवनकार्ये मम जीवनमपि दीपस्य एकवर्तिका इव भवेत्। वर्तिका आत्मानं ज्वालयति, वर्तिका आत्मानं ज्वालयित्वा आत्मनः अस्तित्वम् अपि नाशयति, परन्तु आत्मानं ज्वालयित्वा इतरेभ्यः सर्वेभ्यः प्रकाशं ददाति। एवमेव अस्माकं जीवनमपि स्वशरीरं ज्वालयित्वा जीवनतैलधारया तं दीपं निरन्तरं प्रज्वाल्यमानं संस्थाप्य सर्वेभ्यः प्रकाशं दद्याम। यदि अस्माकं जीवनं तादृशं जीवनं भवति तर्हि तज्जीवनं श्रेष्ठं जीवनं भवितुमर्हति, अद्भुतं जीवनं भवितुमर्हति, दिव्यं जीवनं भवितुमर्हति। तथा अस्माभिः जीवनं जीवनीयम् इत्येव अद्य एतस्याः मातृ अर्चनायाः सङ्कल्पस्य सन्देशः।